श्री सुब्रह्मण्य कवच स्तोत्रम्। अस्य श्री सुब्रह्मण्य कवच स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, श्री सुब्रह्मण्यो देवता, ॐ नम इति बीजं, भगवत इति शक्तिः, सुब्रह्मण्यायेति कीलकं, श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ सां अङ्गुष्ठाभ्यां नमः। ॐ सीं तर्जनीभ्यां नमः। ॐ सूं मध्यमाभ्यां नमः। ॐ सैं अनामिकाभ्यां नमः। ॐ सौं कनिष्ठिकाभ्यां नमः। ॐ सः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। ॐ सां हृदयाय नमः। ॐ सीं शिरसे स्वाहा। ॐ सूं शिखायै वषट्। ॐ सैं कवचाय हूं। ॐ सौं नेत्रत्रयाय वौषट्। ॐ सहस्राय पट्। ॐ भूर्भुवत्सुवरोमिति दिग्बन्धः। ध्यानं। सिन्दूरारुणमिन्दुकान्तिवदनं केयूरहारादिभिः दिव्यैराभरणैर्विभूषिततनुं स्वर्गादिसौख्यप्रदम् अम्बोजाभयशक्तिकुक्कुटधरं रक्ताङ्गरागोज्ज्वलं सुब्रह्मण्यमुपास्महे प्रणमतां भीतिप्रणाशोद्यतम्। सुब्रह्मण्योऽग्रतः पातु सेनानीः पातु पृष्ठतः, गुहो मां दक्षिणे पातु वह्निजं पातु वामतः, शिरः पातु महासेनः स्कन्दो रक्षेल्ललाटकं, नेत्रो मे द्वादशाक्षश्च श्रोत्रे रक्षतु विश्वभृत्, मुखं मे षण्मुखः पातु नासिकां शङ्करात्मजः, ओष्ठौ वल्लीपतिः पातु जिह्वां पातु षडाननः, देवसेनापतिर्दन्तान् चुबुकं बहुलात्मजः, कण्ठं नारकजित् पातु बाहुद्वादश बाहुमान्, हस्तौ शक्तिधरः पातु वक्षः पातु शरोद्भवः, हृदयं वह्निभूः पातु कुक्षिं पात्वम्बिकासुतः, नाभिं शम्भुसुतः पातु कटिं पातु हरात्मजः, ऊरू पातु गजारूढो जानु मे जानवीसुतः, जङ्गे विशाखो मे पातु पादौ मे शिखिवाहनः, सर्वाण्यङ्गानि भूतेशः सर्वधातुश्च पावकिः। सन्ध्याकाले निशीतिन्यां दिवा प्रातर्जलेऽग्निषु दुर्गमे च महारण्ये राजद्वारे महाभये तुमुलेरण्यमध्ये च सर्वदुष्टमृगादिषु चोरादिसाध्वसे भेद्ये ज्वरादिव्याधिपीडने दुष्टग्रहादिभीतौ च दुर्निमित्तादिभीषणे अस्त्रशस्त्रनिपाते च पातु मां क्रौञ्चरन्धकृत्। यः सुब्रह्मण्य कवचम् इष्टसिद्धिप्रदं पठेत् तस्य तापत्रयं नास्ति सत्यं सत्यं वदाम्यहं। धर्मार्थी लभते धर्मम् अर्थार्थी चार्थमाप्नुयात्, कामार्थी लभते कामं मोक्षार्थी मोक्षमाप्नुयात्। यत्र यत्र जपेत् भक्त्या तत्र सन्निहितो गुहः, पूजा प्रतिष्ठा काले च जपकाले पठेदिदं, तेषामेव फलावाप्तिः महापातकनाशनम्। यः पठेत् शृणुयात् भक्त्या नित्यं देवस्य सन्निधौ। इति कुमारतन्त्रे कौशिकप्रश्ने महासंहितायां ஸ்ரீசுப்பிரமணிய கவச்சஸ்தோத்திரம் சம்பூர்ணம். ஸ்ரீ குருப்யோ நமஹ. நாம் இந்த தினத்தில் சுப்பிரமணிய மங்களஸ்தோத்திரமும் பாராயணம் செய்யலாம். இதுல சுப்பிரமணிய மங்களஸ்தோத்திரம் என்றும் சுப்பிரமணிய மங்களாஷ்டகம்னு ரெண்டு ஸ்தோத்திரம் இருக்கு. ரெண்டுத்தையுமே நாம இந்த தினத்துல பாராயணம் செய்து பலன் பெறுவோம். ஸ்ரீ சுப்பிரமணிய மங்களஸ்தோத்திரம். ஸ்ரீ கணேசாய நமஹ. மங்களம் தேவதேவாய ராஜராஜாய மங்களம், மங்களம் நாதநாதாய காலகாலாய மங்களம், மங்களம் கார்த்திகேயாய கங்காபுத்ராய மங்களம், மங்களம் ஜிஷ்ணுஜேஷாய வல்லிநாதாய மங்களம், மங்களம் சம்புபுத்ராய ஜயந்தீஷாய மங்களம், மங்களம் சுகுமாராய सुब्रह्मण्याय सुब्रह्मण्याय मङ्गलं। मङ्गलं तारकजिते गणनाथाय मङ्गलं। मङ्गलं शक्तिहस्ताय वह्निजाताय मङ्गलं। मङ्गलं बाहुलेयाय महासेनाय मङ्गलं। मङ्गलं स्वामिनाथाय मङ्गलं शरजन्मणि। अष्टनेत्रपुरीशाय षण्मुखायास्तु मङ्गलं। कमलासनवागीश वरदायास्तु मङ्गलं। श्रीगौरी गर्भजाताय श्रीकण्ठतनयाय च श्रीकान्तभागिनेयाय श्रीमत्स्कन्दाय मङ्गलम्। श्रीवल्लीरमणायात श्रीकुमाराय मङ्गलम्। श्रीदेवसेनाकान्ताय श्रीविशाखाय मङ्गलम्। मङ्गलं पुण्यरूपाय पुण्यश्लोकाय मङ्गलम्। मङ्गलं पुण्ययशसे मङ्गलं पुण्यतेजसे। ॐ नमो भगवते सुब्रह्मण्याय नमः। इति श्री सुब्रह्मण्य मङ्गलस्तोत्रं सम्पूर्णं। श्री गुरुभ्यो नमः. சர்வமங்களமும் தரவல்ல ஸ்ரீ சுப்பிரமணிய மங்களாஷ்டகம். शिवयो सूनुजायास्तु श्रुतमन्दारशाकिने शिखिवर्यातुरङ्गाय सुब्रह्मण्याय मङ्गलम्। भक्ताभीष्टप्रदायास्तु भवमोघविनाशिने राजराजादिवन्द्याय रणधीराय मङ्गलम्। शूरपद्मादिदैतेय तमिस्रकुलबाणवे तारकासुरकालाय बालकायास्तु मङ्गलम्। वल्लीवदन राजीव मधुपाय महात्मने उल्लसन्मणिकोटीरबासुरायास्तु मङ्गलम्। कन्दर्पकोटिलावण्यनिधये कामदायिने कुलिशायुधहस्ताय कुमारायास्तु मङ्गलम्। मुक्ताहारलसत्कुण्डराजये मुक्तिदायिने देवसेनासमेताय दैवतायास्तु मङ्गलम्। कनकाम्बरसंशोभिकटये कलिहारिणे कमलापतिवन्द्याय कार्तिकेयाय मङ्गलम्। शरकाननजाताय शूराय शुभदायिने शीतभानुसमास्याय शरण्यायास्तु मङ्गलम्। मङ्गलाष्टकमेतन्ये महासेनस्य मानवाः पठन्ति प्रत्यहं भक्त्या प्राप्नुयुस्ते परां श्रियम्। नित्योत्सवो भवत्येषां नित्यश्रीर्नित्यमङ्गलम्। येषां हृदिस्थो भगवान् मङ्गलायतनं गुहः। राजाधिराजवेषाय राजत्कोमलपाणये राजीवचारुनेत्राय सुब्रह्मण्याय मङ्गलम्। इति श्री सुब्रह्मण्य मङ्गलाष्टकं सम्पूर्णं। श्री गुरुभ्यो नमः.